श्रीगणेशाय नमः। अथ सूर्यस्य ध्यानं त्रिपुरा सर्वस्वे। प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशम्। सप्ताश्वगं सत्त्वजहस्तमाद्यं देवं भजेऽहं मिहिरं हृदब्जे। अथ चन्द्रस्य ध्यानं निःसृतमागमे। शङ्खप्रभमेण प्रियं शशाङ्कमीशानमौलिस्थितमीड्यवृत्तं। तमीपतिं नीरजयुग्महस्तं ध्याये हृदब्जे शशिनं ग्रहेशम्। अथ भौमस्य ध्यानम् आगमामृतमञ्जर्यां। प्रतप्तगाङ्गेयनिभं ग्रहेशं सिंहासनस्थं कमलासिहस्तं। सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि। अथ सौम्यस्य ध्यानं भैरवतन्त्रे। सोमात्मजं हंसगतं द्विबाहुं शङ्खेन्दुरूपं ह्यसिपाशहस्तं। दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेऽहम्। अथ जीवस्य ध्यानं भैरवतन्त्रे। तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं। मेधानिधिं हस्तिगतं द्विबाहुं गुरुं स्मरे मानसपङ्कजेऽहम्। अथ शुक्रस्य ध्यानं कुब्जिका सर्वस्वे। सन्तप्तकाञ्चननिभं द्विभुजं दयालुं। पीताम्बरं धृतसरोरुहद्वन्द्वशूलं। क्रौञ्चासनं ह्यसुरसेवितपादपद्मम्। शुक्रं स्मरे द्विनयनं हृदि पङ्कजेऽहम्। अथ शनेर्ध्यानं शुभदमागमामृते। नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं पाशभुजङ्गपाणिं। सुरासुराणां भयदं द्विबाहुं शनि स्मरे मानसपङ्कजेऽहम्। अथ सैंहिकेयस्य ध्यानं वामकेश्वरतन्त्रे। शीतांशुमित्रान्तकमीड्यरूपं घोरं च वैडूर्यनिभं विबाहुं। त्रैलोक्यरक्षाप्रदम् इष्टदं च राहुं ग्रहेन्द्रं हृदये स्मरामि। अथ केतोश्च ध्यानं तन्त्रसागरे। लाङ्गुलयुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमे
वीरम् कृष्णाम्बरं शक्तित्रिशूलहस्तं केतुं भजे मानसपङ्कजेऽहम् इति नवग्रहध्यानम् सम्पूर्णम्। श्रीगणेशाय नमः। अथ सूर्यस्य ध्यानं त्रिपुरा सर्वस्वे प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशम् सप्ताश्वगं सत्त्वजहस्तमाद्यं देवं भजेऽहं मिहिरं हृदब्जे। अथ चन्द्रस्य ध्यानं निःसृतमागमे शङ्खप्रभमेण प्रियं शशाङ्कमीशानमौलिस्थितमीड्यवृत्तम् तमीपतिं नीरजयुग्महस्तं ध्याये हृदब्जे शशिनं ग्रहेशम्। अथ भौमस्य ध्यानम् आगमामृतमञ्जर्यां प्रतप्तगाङ्गेयनिभं ग्रहेशं सिंहासनस्थं कमलासिहस्तं सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि। अथ सौम्यस्य ध्यानं भैरवतन्त्रे सोमात्मजं हंसगतं द्विबाहुं शङ्खेन्दुरूपं ह्यसिपाशहस्तं दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेऽहम्। अथ जीवस्य ध्यानं भैरवतन्त्रे तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं मेधानिधिं हस्तिगतं द्विबाहुं गुरुं स्मरे मानसपङ्कजेऽहम्। अथ शुक्रस्य ध्यानं कुब्जिका सर्वस्वे सन्तप्तकाञ्चननिभं द्विभुजं दयालुं पीताम्बरं धृतसरोरुहद्वन्द्वशूलं क्रौञ्चासनं ह्यसुरसेवितपादपद्मं शुक्रं स्मरे द्विनयनं हृदि पङ्कजेऽहम्। अथ शनेर्ध्यानं शुभदमागमामृते नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं पाशभुजङ्गपाणिं सुरासुराणां भयदं द्विबाहुं शनिं स्मरे मानसपङ्कजेऽहम्। अथ सैंहिकेयस्य ध्यानं वामकेश्वरतन्त्रे शीतांशुमित्रान्तकमीड्यरूपं
घोरं च वैडूर्यनिभं विबाहुं त्रैलोक्यरक्षाप्रदम् इष्टदं च राहुं ग्रहेन्द्रं हृदये स्मरामि। अथ केतोश्च ध्यानम् तन्त्रसागरे लाङ्गुलयुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमेकवीरम् कृष्णाम्बरं शक्तित्रिशूलहस्तं केतुं भजे मानसपङ्कजेऽहम्। इति नवग्रहध्यानम् सम्पूर्णम्। श्रीगणेशाय नमः। अथ सूर्यस्य ध्यानं त्रिपुरा सर्वस्वे प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशम् सप्ताश्वगं सत्त्वजहस्तमाद्यं देवं भजेऽहं मिहिरं हृदब्जे। अथ चन्द्रस्य ध्यानं निःसृतमागमे शङ्खप्रभमेण प्रियं शशाङ्कमीशानमौलिस्थितमीड्यवृत्तम् तमीपतिं नीरजयुग्महस्तं ध्याये हृदब्जे शशिनं ग्रहेशम्। अथ भौमस्य ध्यानम् आगमामृतमञ्जर्यां प्रतप्तगाङ्गेयनिभं ग्रहेशं सिंहासनस्थं कमलासिहस्तं सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि। अथ सौम्यस्य ध्यानम् भैरवतन्त्रे सोमात्मजं हंसगतं द्विबाहुं शङ्खेन्दुरूपं ह्यसिपाशहस्तं दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेऽहम्। अथ जीवस्य ध्यानम् भैरवतन्त्रे तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं मेधानिधिं हस्तिगतं द्विबाहुं गुरुं स्मरे मानसपङ्कजेऽहम्। अथ शुक्रस्य ध्यानम् कुब्जिका सर्वस्वे सन्तप्तकाञ्चननिभं द्विभुजं दयालुं पीताम्बरं धृतसरोरुहद्वन्द्वशूलं क्रौञ्चासनं ह्यसुरसेवितपादपद्मं शुक्रं स्मरे द्विनयनं हृदि पङ्कजेऽहम्। अथ शनेर्ध्यानं शुभदमागमामृते नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं
पाशभुजङ्गपाणिं सुरासुराणां भयदं द्विबाहुं शनिं स्मरे मानसपङ्कजेऽहम्। अथ संहिकेयस्य ध्यानं वामकेश्वरतन्त्रे शीतांशुमित्रान्तकमीड्यरूपं घोरं च वैडूर्यनिभं विबाहुं त्रैलोक्यरक्षाप्रदम् इष्टदं च राहुं ग्रहेन्द्रं हृदये स्मरामि। अथ केतोश्च ध्यानम् तन्त्रसागरे लाङ्गुलयुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमेकवीरम् कृष्णाम्बरं शक्तित्रिशूलहस्तं केतुं भजे मानसपङ्कजेऽहम्। इति नवग्रहध्यानम् सम्पूर्णम्। श्रीगणेशाय नमः। अथ सूर्यस्य ध्यानं त्रिपुरा सर्वस्वे प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशम् सप्ताश्वगं सत्त्वजहस्तमाद्यं देवं भजेऽहं मिहिरं हृदब्जे। अथ चन्द्रस्य ध्यानं निःसृतमागमे शङ्खप्रभमेण प्रियं शशाङ्कमीशानमौलिस्थितमीड्यवृत्तं तमीपतिं नीरजयुग्महस्तं ध्याये हृदब्जे शशिनं ग्रहेशम्। अथ भौमस्य ध्यानम् आगमामृतमञ्जर्यां प्रतप्तगाङ्गेयनिभं ग्रहेशं सिंहासनस्थं कमलासिहस्तं सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि। अथ सौम्यस्य ध्यानं भैरवतन्त्रे सोमात्मजं हंसगतं द्विबाहुं शङ्खेन्दुरूपं ह्यसिपाशहस्तं दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेऽहम्। अथ जीवस्य ध्यानं भैरवतन्त्रे तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं मेधानिधिं हस्तिगतं द्विबाहुं गुरुं स्मरे मानसपङ्कजेऽहम्। अथ शुक्रस्य ध्यानं कुब्जिका सर्वस्वे सन्तप्तकाञ्चननिभं द्विभुजं दयालुं पीताम्बरं धृतसरोरुहद्वन्द्वशूलं क्रौञ्चासनं
शुक्रं स्मरे द्विनयनं हृदि पङ्कजेऽहम् अथ शनेर्ध्यानं शुभदमागमामृते नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं पाशभुजङ्गपाणिं सुरासुराणां भयदं द्विबाहुं शनिं स्मरे मानसपङ्कजेऽहम् अथ संहिकेयस्य ध्यानं वामकेश्वरतन्त्री शीतांशुमित्रान्तकमीड्यरूपं घोरं च वैडूर्यनिभं विबाहुं त्रैलोक्यरक्षाप्रदम् इष्टदं च राहुं ग्रहेन्द्रं हृदये स्मरामि अथ केतोश्च ध्यानं तन्त्रसागरे लाङ्गुलयुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमेकवीरम् कृष्णाम्बरं शक्तित्रिशूलहस्तं केतुं भजे मानसपङ्कजेऽहम् इति नवग्रहध्यानं सम्पूर्णम्। श्रीगणेशाय नमः। अथ सूर्यस्य ध्यानं त्रिपुरा सर्वस्वे प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशम् सप्ताश्वगं सत्त्वजहस्तमाद्यं देवं भजेऽहं मिहिरं हृदब्जे अथ चन्द्रस्य ध्यानं निःसृतमागमे शङ्खप्रभमेण प्रियं शशाङ्कमीशानमौलिस्थितमीड्यवृत्तं तमीपतिं नीरजयुग्महस्तं ध्याये हृदब्जे शशिनं ग्रहेशम् अथ भौमस्य ध्यानम् आगमामृतमञ्जर्यां प्रतप्तगाङ्गेयनिभं ग्रहेशं सिंहासनस्थं कमलासिहस्तं सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि अथ सौम्यस्य ध्यानं भैरवतन्त्रे सोमात्मजं हंसगतं द्विबाहुं शङ्खेन्दुरूपं ह्यसिपाशहस्तं दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेऽहम् अथ जीवस्य ध्यानं भैरवतन्त्रे तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं मेधानिधिं हस्तिगतं द्विबाहुं गुरुं स्मरे मानसपङ्कजेऽहम्
शुक्रस्य ध्यानं कुब्जिका सर्वस्वे सन्तप्तकाञ्चननिभं द्विभुजं दयालुं पीताम्बरं धृतसरोरुहद्वन्द्वशूलं क्रौञ्चासनं ह्यसुरसेवितपादपद्मम् शुक्रं स्मरेद्विनयनं हृदि पङ्कजेऽहम् अथ शनेर्ध्यानं शुभदमागमामृते नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं पाशभुजङ्गपाणिं सुरासुराणां भयदं द्विबाहुं शनि स्मरे मानसपङ्कजेऽहम् अथ सैंहिकेयस्य ध्यानं वामकेश्वरतन्त्रे शीतांशुमित्रान्तकमीड्यरूपं घोरं च वैडूर्यनिभं विबाहुम् त्रैलोक्यरक्षाप्रदम् इष्टदं च राहुं ग्रहेन्द्रं हृदये स्मरामि अथ केतोश्च ध्यानं तन्त्रसागरे लाङ्गुलयुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमेकवीरम् कृष्णाम्बरं शक्तित्रिशूलहस्तं केतुं भजे मानसपङ्कजेऽहम् इति नवग्रहध्यानम्